నమో వెంకటేశాయ. యస్య స్మరణమాత్రేణ జన్మ సంసార బంధనాత్ విముచ్యతే. నమస్తస్మై విష్ణవే ప్రభవిష్ణవే. శ్రీ కలియుగ ప్రత్యక్ష దైవమైనటువంటి శ్రీ వెంకటేశ్వర స్వామి వారి యొక్క దివ్య సన్నిధిలో ఈ రోజున శ్రీ శుక్లయజుర్వేదం కాన్వశాఖంలో భాగముగా యజ్ఞ యాగాది క్రతువులు సంబంధించినటువంటి అగ్ని చయన మంత్రములు, భూసూక్త మంత్రములు పారాయణము చేయుచున్నాము. ఓం అసున్వంతమయాజమానమిచ్ఛస్తేన స్యేత్యా మన్వేః తస్కారస్య అన్యమస్మదిచ్ఛసాత ఇత్యానమో దేవి నిరురుతే తుభ్యామస్తు. ఈ భూ ఆకర్షణ మంత్రములు, అగ్ని చయన మంత్రములన్నీ కూడా ఈ రోజున పారాయణం చేయుచున్నాము. కావున భక్త మహాశయులందరూ కూడా ఈ యొక్క వేద శ్రవణాన్ని తిలకించి స్వామివారి యొక్క అనుగ్రహం పొందవలసిందిగా కోరుచు పారాయణం ప్రారంభము చేయుచున్నాము. వందేహం మంగళాత్మానం భాస్వంతం వేద విగ్రహం యాజ్ఞవల్క్యం మునిశ్రేష్టం జిష్ణుం హరిహర ప్రభం జితేంద్రియం జితక్రోధం సదా ధ్యానపరాయణం ఆనందనిలయం వందే యోగానందమునీశ్వరం. ఏవం ద్వాదశ నామాని త్రికాలే యః పఠేన్నరః యోగీశ్వర ప్రసాదేన విద్యావాన్ ధనవాన్ భవేత్. వేదాంత వేద్యం సకలాగమధ్యం సదా దయా సింధుమనంతరూపం శ్రీయాజ్ఞవల్క్యం పరిపూర్ణచంద్రం శ్రీమద్గురుం నిత్యమహర్నమామి. గణానాం త్వా గణపతిగ్గో హవామహే ప్రియాణాం త్వా ప్రియపాతిగ్గో హవామహే నిధీనాం త్వా నిధిపతిగ్గో హవామహే వసో మమ. ప్రణోయచ్చత్వర్యమా ప్రపూషా ప్రసరస్వతీ దేవీ దాతు నః. హర్యమణం బృహస్పతిమింద్రం దానాయ చోదయ. వాచం విష్ణుర్గో సరస్వతీ గో సవితారం చ వాజినం. పావనానః సరస్వతీ వాజేభిర్వాజనీవతి. యజ్ఞం వస్తు ధియా వాసుః యుంజానః ప్రథమం మనస్తత్వాయా సవితా ధియాః. అగ్నేర్జ్యోతిర్నిచాయ్య పృథివ్యా అద్యా భారతో యుక్తేన మనసా వయం దేవస్యా సవితుః సవే. స్వర్గేయాయ శక్త్యా యుక్వాయా సవితా దేవాన్ స్వర్యతో ధియా దివం. బృహద్యోతిః కరిష్యతః సావితా ప్రసోవాతితానం. యుంజతే మనముదయుంజతే ధియో విప్రా విప్రస్య బృహతో వీ
पश्चिताः निहोत्रा दधेवयो नाविदेकयन्महि देवस्य सवितुः परिष्टुतिः युजेवाम् ब्रह्मा पूर्व्यम् नमोभिर्विश्लोकायेतु पथ्येव सूरेः शृण्वन्तु विश्वे अमृतस्य पुत्रा आयेधामानि दिव्यानि तस्थुः यस्य प्रयानमन्वन्ययुध्ययोर्देवा देवस्य महिमा नमोजासा यः पार्थिवानि विममे स एतासो रजागोंसि देवः सविता माहित्वरा प्रसोवयज्ञम् प्रसोवयज्ञपातिम् भगाय दिव्योगम् धर्मह्ये तपूह्येतम् न पुनातु वाचस्पतिर्वाचम् न स्वदतु इमन्नो देव सवितर्यज्ञम् प्रणाय देवाव्यज्ञो सखिविदज्ञो सत्राजितम् धनजितज्ञस्वर्जितम् रजास्तोमज्ञो समर्थय गायत्रेण रथन्तरम् बृहद्गायत्र वर्तनि स्वाहा देवस्य त्वा सवितुः प्राश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् आराधे गायत्रेण छन्दासाङ्गिरस्वत्प्रोथिव्या सदस्थादग्निम् बोधिष्यामङ्गिरस्वदाभारा त्रैष्टोभेन छन्दासाङ्गिरस्वतो अभ्रेरसि नार्यासि त्वया वयमग्निज्ञो शाखे मखनीतुम् सहस्थ आजागातेन छन्दासाङ्गिरस्वतो हस्ता आधाय सविता बिभ्रदभृग्यो हिरण्ययी अग्नेर्ज्योतिर्निचाय पृथिव्या अद्य भारतानुष्टुभेन छन्दासाङ्गिरस्वतो प्रतोत्रम् वाजिन्नाद्रवरिष्ठामनो संवतम् दिवि ते जन्म परममन्तरिक्षेतवनाभिः पृथिव्याभियो निरितो युञ्जाता गोरासाभम् युवमस्मिन्यामे वृषन्वसु अग्निम् भरन्तमस्मयम् योगे योगे तमस्तारम् वाजे वाजे हवामहे सखाय इन्द्रामोदये प्रभोर्वन्नेज्ञा वक्रामन्नशस्ति रुद्रस्य गानापत्यम् मयो भूरेहि उर्वन्तरिक्षम् वीः
स्वस्तिकौ ज्योतिरभायानि कृण्वन् पूष्णा सयुजा सह पृथिव्या सदस्थादग्निम्बोरीष्यामङ्गिरस्वराभारा अग्निम्बोरीष्यामङ्गिरस्वदच्छे मोऽग्निम्बोरीष्यामङ्गिरस्वद्भारिष्यामः अन्वग्निरुषसामग्रामख्यदन्वः निप्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मीननुद्या वा पृथिवी आकादन्था आगत्य वाच्यध्वानग्रो सर्वा मृधो विधूनुते अग्निग्रो सधस्थे महति चक्षुषा निचीकीषते आक्रम्य वाजन् पृथिवीमग्निमिच्छरुचा त्वम् भूमेर्भृत्वा यानो ब्रूहि यतः कने मतम् वयम् द्यौस्ते पृष्ठम् पृथिवी सदस्थामात्मान्तरिक्षग्र समुद्रो योनिः वीक्षाय चक्षुषा त्वमभितिष्ठ पृतन्यतः उत्क्राममहते सौभागायास्मादास्ताद्रविणोदावाजिन् वयग्रस्यामसुमतौ पृथिव्या अग्निम् खनन्त उपस्थे अस्याः उदक्रमेन्द्रविनोदावाच्यर्वाकस्सु लोकग्रसुप्रोतम् पृथिव्याम् तदहनेम सुप्रतीकमग्निग्रस्वरुहाना अधिना कामुत्तमम् आत्माधिधर्मि मनसा घृतेन प्रदक्षियन्तम् भुवनानि विश्वा पृथुन्दिरश्चामया सा बृहन्तम् यजिष्ठमन्नैरभसन्दृशानम् आविश्वतः प्रत्यञ्जम् जिगर्म्य रक्षसा मनसा तज्जोषेत मर्यश्री स्पृहयद्वर्णो अग्निर्नाभिमृशे तन्वाजर्भोराणः परिवाजापतिः कविरग्निर्हव्यान्यक्रमीत् दधग्रत्रालिदाशुषे परित्वाग्ने पुरम् वयम् विप्रज्ञादहस्य धीमहि दृशद्वर्णम् दिवे दिवेभ्येत्तारम् भङ्गुरावाताम् त्वमग्नेद्युभिस्त्वमासु सूक्ष्मनिस्त्वमध्यस्त्वमश्मानस्परि त्वम् वनेभ्यस्त्वमोषारीभ्यस्त्वम् नृणान् रोपते जायसे शुचिः देवस्य त्वा सवितुः प्रासवेश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् पृथिव्या
ज्योतिष्मन्दाग्निम्बोरीश्यामङ्गिरस्वत्खानामि ज्योतिष्मन्दन्वाग्ने सुप्रतीकमजस्रेण भानुना दीद्यातम् शिवम् प्रजाभ्यो हि ज्ञासन्दम् पृथिव्या सदस्थादग्निम्बोरीश्यामङ्गिरस्वत्खानामः अपाम् पृष्ठमासि योनिरग्ने समुद्रमभितः पिन्वामानम् वर्धमानो महाम् आदपुष्कारे दिवो मात्राय परिम्ना प्रागस्व शर्मा च स्थो वर्मा च स्तोर्छिद्रे बहुले उभे व्यजस्वती संवासाधाम् मृतमग्निम्बोरीष्यम् संवासाधाग्स्वर्विरा समीचीपुरासात्मना अग्निमन्तर्भारिष्यन्ति ज्योतिष्मन्तमजस्रमितो पुरीष्योति विश्वभारा अथर्वात्वा प्रथमो गिरामन्थदग्ने वामग्ने पुष्करादध्यधर्वानिरामन्थता मूर्ध्नो विश्वस्य वाघताः तमुत्वारध्यम् ऋषिः पुत्रयीधे अथर्वणः वृत्रहरम् पुरन्दरम् तमुत्वापाद्यो वृषा समीधे तस्योहन्तामम् धनञ्जय गोरणे रणे सीताहोरस्वगो लोके चिकित्वान् सादया यज्ञसो कृतस्य योनौ देवान् हविषाय जास्यग्ने बृहत्यजामाने वयोधाः निहोताहो दृशदाने विदानस्त्वेषोऽधि दिवा आसदत्सु दक्षाः अदग्धव्रतप्रमतिर्वसिष्ठः सहस्रम् भरः शुचिजिह्वो अग्निः सर्गसेरस्वमहा आशिषोचस्वदेववीतामहा विधो ममग्ने अनुशम्येद्यसृजप्राशस्तदर्शनम् अहो देवीरुपासृजमधोमतीरयक्ष्माय प्रजाभ्याः तासामास्तानादुज्जिहतामोषाधयः सुविप्पलाः सन्ते वायुर्मा करिष्मा दधातु तानाय हृदायम् यद्विकस्तम् यो देवानाम् चरासि प्राणथे न कस्मै देववशालस्तु तुभ्यम् सुजातो ज्योतिषा सह शर्मवरोधमासादस्वाहा वासो अग्ने विश्वरोपगम् संयायस्व विभावसो उदोतिष्ठस्वध्वरावानो
त्वमिराग्ने याहि सुषस्तिभिः ऊर्ध्व ऊषुणा पोतये तिष्ठा देवो न साविता ऊर्ध्वो मायस्य सनिकाय रञ्जभिर्भागद्भिर्विह्वयामहे स जातो गर्भो असिरोदस्योरग्ने चारुर्विभूत ओषाधीषु चित्रशिशुः परितमागस्य त्वम् प्रमातृभ्यो अधिकविक्रदग्गाः स्थिरो भाववीड्वङ्ग आशुर्भावभाज्यर्वन् पृथुर्भावसुषदस्त्वमग्ने पूरिषवाहनः शिवो भावप्रजाभ्यो मानुषेभ्यस्त्वमङ्गिरः माद्यावा पृथिवी अभिषोचीर्मान्तरिक्षम् मा वनस्पति प्रैरो वाजीकविक्रदन्नानादद्राता भस्मत्वा भरन्नग्निम् पूरिष्यम् आभाध्यायोषः पुरा वृषाग्निम् वृषाणम् भरन्नवाम् गर्भज्ञो समुद्रियम् अग्रहायाहि वीतये प्रदज्ञो सत्यमृतज्ञो सत्यमग्निम् पूरिष्यामङ्गिरश्वद्धारामः ओषाधयः प्रवीमोदध्वमग्निमेतज्ञो शिवमायन्तामभ्यत्रायुष्माः व्यस्यन्विश्वा अवीरा अवीवा निषीदन् नो अपादुर्मदिञ्जाहि ओषाधयः प्रवीर्भेत पुष्पावती सुपिप्पलाः अयम् वो गर्भाऋत्वियः प्रत्नज्ञो सधस्थमासादतो विपाजासा पृथुना सोषोजानो बाधस्वद्विषो रक्षसो अमीवाः सुशर्माणो बृहतः शर्माणि स्यामग्नेरहग्गो सुहवस्य प्रणीतौ आपोहिष्ठामायो भुवस्तान ऊर्जे दधातना महेरणाय जक्षासे यो शिवता भोरसस्तस्य भाजयते हनाः उदवीरेव मातरः तस्मा अरङ्गमामभो यस्य क्षया यजन्वाथा आपो जनयाथा जनः मित्रः सर्गासृज्या पृथिवीम् भूमिम् च ज्योतिषा सह सुजातम् जातवेदसमयक्ष्मायत्वासज्ञो स्रोजामि प्रजाभ्याः रुद्राः सर्गासृज्या पृथिवीम् बृहज्योतिः समीधिरे तेषाम् भानुरजस्रयच्छुक्रो देवेषु रोचते
सर्गो दृष्टाम् वसुभिरुद्रैर्धीरैः कर्मण्यामृतम् हस्ताभ्याम् रुद्रीम् कृत्वा सिनीवाली कृणोतु ताम् सिनीवाली शोकभर्ता शोकवीरास्वौ पशा साधुभ्यामदिते मह्योखाम् दादातु हस्तायो उखान् कृणोतु शक्या बाहुभ्यामदितिर्धिया माता पुत्रम् यथोपस्थे साग्निम् बिभर्तु गर्भ मखस्य शिरो शिवसावस्मादृण्वन्तु गायत्रेण छन्दसाङ्गिरस्मध्रुवासि पृथिव्यासि धारयामय प्रजाज्ञो रायस्पोषम् गौपत्यज्ञो सुवीर्यज्ञो सजातान्यरामाणाय रुद्रास्वा गृह्णन्तु त्रैश्चोभेन छन्दासाङ्गिरस्वध्रुवास्यन्तरिक्षमसि धारयामय प्रजाज्ञो रायस्पोषम् गौमत्यज्ञो सुवीर्यज्ञो सजातान्यजामानाय आदित्यास्त्वा कृण्वन्तु जागातेन छन्दासाङ्गिरस्वध्रुवासि द्यौरासि धारयामय प्रजाज्ञो रायस्पोषम् गौपत्यज्ञो सुवीर्यज्ञो सजातान्यजामानाय विश्वे त्वा देवा वैश्वानराः कृण्वन्त्वानष्टुभेन छन्दासाङ्गिरस्वध्रुवासि दिशोऽसि धारयामय प्रजाज्ञो राजस्पोषम् गौपत्यज्ञो सुवीर्यज्ञो सजातान्यजामानाय आदित्यैरास्नास्यति विलम् गृह्णातु कृत्वा यसा महीमुखा मृण्मयी योनिमग्नये पुत्रेभ्यः प्रायच्छदतीति श्रवयानिति वसामस्माधूपयन्तु गायत्रेण छन्दासाङ्गिरस्वद्रुद्रास्माधूपयन्तु त्रैशोभेन छन्दासाङ्गिरस्वतु आदित्यास्माधूपयन्तु जागातेन छन्दासाङ्गिरस्वद्विश्वे देवा वैश्वानराभूपयन्त्वानुष्टुभेन छन्दासाङ्गिरस्वतु इन्द्रस्त्वाधूपयतु वरुणस्त्वाधूपयतु विष्णुस्त्वाधूपयतु अदितिस्त्वा देवी विश्वदेव्यावती पृथिव्याः सधस्थे अङ्गिरस्वत्कानत्वमता देवानाम् त्वापत्नी देवीर्विश्वदेव्यावती पृथिव्याः सधस्थे अङ्गिरस्वद्दाधूखे धिषणास्त्वा देवी विश्वदेव्यावती पृथिव्याः सधस्थे अङ्गिरस्वदभीन्दतामुखे परोत्रेष्ट्वा देवीर्विश्वदेव्या
सदस्थे अङ्गिरस्वच्छ्रापयन्तूखे ज्ञास्वा देवीर्विश्वदेव्यावतीः पृथिव्या सदस्थे अङ्गिरस्वत्पाचन्दूखे जनायस्वाच्छिन्नपत्रा देवीर्विश्वदेव्यावतीः पृथिव्या सदस्थे अङ्गिरस्वत्पाचन्दूखे मित्रस्याचर्षणी धृतो वो देवस्य सानसि द्युम्नम् चित्रश्रावस्तमम् देवस्त्वा सवितोद्वापतु सुपाणिस्वम् गुरिस्सु बाहुरुतशक्या अव्याधमाना पृथिव्यामाशादृश आप्रोणा उत्थाया बृहति भवोदोदिष्ठध्रुवा त्वम् मित्रैताम् तामुखाम् परिदधाम्यभित्या येषामाभेदि वसवस्माच्छृण्वन्तु गायत्रेण छन्दासाङ्गिरस्वद्रुत्रास्माच्छृण्वन्तु त्रैष्टोभेन छन्दासाङ्गिरस्वतु आदित्यास्माच्छृण्वन्तु जागाचेन छन्दासाङ्गिरस्वद्विश्वे त्वा देवा वैश्वानरा आच्छृण्वन्त्वानुष्टुभेन छन्दासाङ्गिरस्वतु आगोतिमग्निम् प्रयुजग्स्वाहा मनो मेधामग्निम् प्रयुजग्स्वाहा चित्तम् विज्ञातमग्निम् प्रयुजग्स्वाहा वाचो विधोतिमग्निम् प्रयुजग्स्वाहा प्रजापतये मनाभे स्वाहाग्नये वैश्वानराय स्वाहा विश्वो देवस्य नेतुर्मत्तो पुरेत सख्यम् विश्वो राज ईशुध्यति द्युम्नम् रोनेत पुष्यसे स्वाहा मासु भित्था मासु ऋषोम् मा धृष्णुवेरयस्वसु अग्निश्चेदङ्गारिष्यथः दृग्नोहस्वदेवि पृथिवी स्वस्तया आसुरी माया स्वधया कृतासि जुष्टम् देवेभ्य इदमस्तु हव्यमरिष्टा त्वमदीः यज्ञे अस्मिन् द्वृन्नः सर्पिरासुतिः प्रत्रोः तावरेण्यः सः तस्पुत्रो अद्भूतः परस्या अधिसम्मतो वाराम् अभ्याताराम् यत्राहमस्मिताम् आवा परमस्याः परावतो रोहिणस्वरिहागाहि पुरीष्यः पुरप्रियो नेत्वन्तरामृधाः यदग्ने कानि कानि चिदाते दारूणि दध्मसि सर्वम् तदस्तु ते घृतम् दज्जोषस्वयविष्ट्या यदद्योपजिह्वीक्राय द्वम्रो आदिसर्पादि सर्वम् तदस्तु ते घृतम् दज्जोषस्वयविष्ट्या
सन्तोष्वाय प्रतिष्ठाते घासमस्मै राजस्पोषेण समिषामरन्तोऽग्ने माते प्रतिवेशारिषामा नाभा पृथिव्या स्वामिधाने अग्नौ राजस्पोषाय बृहते हवामहे इरम् मदम् बृहदुक्थम् यजत्रम् जेतारमग्निम् वृदानासु सासहिम् यास्सेना अभीत्वारीरा व्याधिनीरुदानावुता ये स्तेना ये ततस्कारास्ताद्गुस्ते अग्नेऽपि दधाम्यास्ये दद्गुष्ट्राभ्याम् मलिम् लोञ्जम् यैस्तस्कारा उता हनुभ्यागस्तेनान् भागवस्ताग्रस्त्वङ्घादसुखादृतान् ये जनेषु मलिम् लावस्तेना सस्तस्कारावने ये रक्षेष्वघायवस्तार्गस्ते दधामि जम्भायो यो अस्मभ्यामरातीयाद्यश्चानो द्वेषाते जनाः निन्दाद्यो अस्मान् धिप्सा च सर्वम् ब्रह्मस्मसा कुरु सद्गोषेतम् मे ब्रह्म सद्गोषेतम् वीर्यम् बलम् सद्गोषेतम् क्षत्रम् जिष्णु यस्याहमस्मि पुरोहितः उदेशाम् बाहु आदिरमुद्वक्षो अधो बलम् क्षिणोमि ब्रह्मणामित्रानुन्नायामि स्वा अहम् अन्नापरेण्यस्य नो देह्यनमीवस्य सुष्मिनाः प्रदातारम् दारिष ऊर्जम् नो देहि द्विपदे चतुष्पदे विश्वकर्मणे स्वाहा पुनस्त्वादित्या रुद्रावसावः समिन्धताम् पुनर्ब्रह्माणो वसुमेधयज्ञैः घृतेन त्वम् तन्वम् वर्धयस्व सत्याः सन्तु यजमानस्य कामा स्वाहा दृश्राणो रुक्मभुर्व्याप्यद्यो दुर्वर्षमायुश्रिये रोचानः अग्निरनुतो अभवद्वयो हिर्यते नन्द्यौरजानयत् सुरेताः नक्तोषासा समानसा विरूपे धापये ते शिशुमे गग्गोसमीची द्यावाक्षामा रुक्मो अन्तर्विभाति देवा अग्निन्धारयन्द्रविनोदाः विश्वारोपाणि प्रतिमुञ्चते कविः प्रासावेद्भद्रम् विमते चतुष्पदे विनाकामख्यः सविता वरेण्यो नः प्रयाणमुषसो विराजति
सुपर्णोऽसि गरुत्माद्यस्त्रिवृत्ते शिराः गायत्रम् जक्षद्बृहद्रथन्तरे पक्षौ स्तोमा आत्मा छन्दाग्रस्यङ्गानियजोगुंषि नाम सामाते तनोर्वामदेव्यम् यज्ञायज्ञयम् गच्छन्धिष्ट्या शफाः सुपर्णोऽसि गरुत्मान्दिवम् गच्छस्वः पता विष्णोक्रमोऽसि सपत्रः गायत्रम् छन्द आरोह पृथिवीमनुविक्रामस्व विष्णोक्रमोऽस्यभिमातिः त्रैष्टोभम् छन्द आरोह अन्तरिक्षमनुविक्रामस्व विष्णोक्रमोऽस्य राकीयतो अन्ताजागातम् छन्द आरोह देवमनुविक्रामस्व विष्णोक्रमोऽसि शत्रो यतो हन्तानुष्टुभम् छन्द आरोह दिशो नो विक्रामस्व अक्रन्ददग्निस्तनयन्निभद्यो क्षामारेरिहद्विरुधः समञ्जन् सद्यो जज्ञानो विहिविद्वो अख्यदारो दासी भानुना भात्यन्तः द्यौ शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषाधयः शान्तिः वनस्पतयः शान्तिः शान्तिरेव शान्तिः श्रियः कान्ताय कल्याणनिधये निधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ